नमस्ते स्नेहितरे श्रीपूर्णबोधगुरुतीर्थपयोब्दिपार श्रीपूर्णबोधगुरुतीर्थपयोब्दिपार कामारीमाक्ष विषमाक्षशिरः स्मृशन्ति कामारीमाक्ष विषमाक्षशिरः पूर्वोत्तरामित तरङ्गचरत्सु अंस देवालिसेवित पराङ्ग्रि पयोजलग्न पूर्वोत्तरामित तरङ्गचरत्सु अंस देवालिसेवित पराङ्घ्रिपयोजलग्न जीवेशभेदगुणपूर्तिजगत्सु सत्त्व नीचोच्चभावमुखनक्रगणैः समेता जीवेशभेदगुणपूर्तिजगत्सु सत्त्व नीचोच्चभावमुखनक्रगणैः समेता दुर्वाध्यजा पतिगिलैः गुरुराघवेन्द्रा वाग्देवता सरिदमुं विमलीकरोतु दुर्वाद्यजापतिगिलैगुरुराघवेन्द्रा वाग्देवता सरिदमुं विमलीकरोतु श्रीराघवेन्द्रः सकलप्रधाता स्वपादकञ्जद्वयभक्तिमद्भ्यः अघाद्रिसंवेदना दृष्टिवज्रः क्षमासुरेन्द्रोवतु मां सदायम् अगाद्रिसंभेदनदृष्टिवज्रः क्षमा सुरेन्द्रोवतु मां सदायम् श्रीराघवेन्द्रो हरिपादकञ्ज निषेवणाब्लब्ध समस्तसम्पद् देवस्वभावो दिविज ध्रुमोय मिष्टप्रदो मे सततं भव्यस्वरूपो भवदुःखतुलसङ्गाग्निचर्यः भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली निग्रहेशो धुहृत्ययो पप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्र त्यर्तिमोकत्वनिदानभाषः विद्वत् परिज्ञेयमहाविशेषो वाग्वैकरी विद्वत् विद्वद् परिज्ञेयमहाविशेषो वाग्वैकरी निर्जितभव्यशेषः वाग निर्जित सन्तानसम्पत्परिशुद्धभक्ति विज्ञानवाग्देहसुपाटवादिन् सन्तानसम्पत् परिशुद्धभक्ति विज्ञानवाग्देहसुपाटवादि दत्व शरीरोत्थसमस्तदोषान्नत्वा स नो व्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयः सुरनदीमुख्याफगः साधितसङ्ख्यानुत्तमपुण्यसङ्गविलसत् प्रख्यातपुण्यावह दुःस्थपत्रय नाशनो भुवि महावन्द्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धिधो ग्रह महापापपहस्तं श्रये ग्रह महापापपहस्तं श्रये यत पादकञ्जरजसा परिभूषिताङ्ग यत्पादपद्ममधुपायितमानसाये यत पादकञ्जरजसा यत पाद परिभूषिताङ्ग यत्पादपद्ममधुपायितमानसाये यतपादपद्मपरिकीर्तना परिकीर्तन जीर्णवाचः तद्दर्शनं दुरितकाननधावभूतं जीर्णवाचः तद् दर्शनं दुरितकाननधावभूतं दुरितकानन सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्वमथावर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो गुरुम्ने स्याद् भयापः ज्ञानभक्तिसुपुत्रायुषः श्रीपुण्यवर्धनः श्रीपुण्यवर्धनः प्रतिवादिजया स्वान्थभेदचिह् गुरुः प्रतिवादिजया स्वान्थभेदचिह्नादरो गुरुः सर्वविद्या प्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतः शिशः समुपेक्षितभावजः अपेक्षितप्रधात्तान्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतः शिशः समुपेक्षितभावजः अपेक्षितप्रधात्तान्यो अपेक्षितप्रधान्यो राघवेन्द्रान्न विद्यते दया दाक्षिण्यवैराग्यवाक्पटव मुकाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्ति संशयपस्मृतिक्षयः तन्द्राकम्पवचः कौण्ठ्य मुकाहे चेन्द्रियोद्भवः दोषास्ते नाशमायान्ति राघवेन्द्र दोषास्ते नाशमायान्ति राघवेन्द्र प्रसादतः श्री श्रीराघवेन्द्राय नमः त्याष्ठक्षरमन्त्रतः जपितात् भावितानित्यमिष्ठार्थः स्युन्र संशयः अन्तुनः कायजान् दोषान् समुद्भवान् सर्वनपि पुमर्थाश्च धाधातु गुरुरात्मवेत् गुरुरात्मवेत् इति कालत्रये नित्यम् इति कालत्रये नित्यं प्रार्थनां यः करोति सः इहमुत्राप्त सर्वेष्ठो मोदते नात्र संशयः इहमुद्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्यमहिमालोके राघवेन्द्रो महायशः श्रीमद्वमथा दुग्धाब्धि चन्द्रोवतु सदा नगः चन्द्रोवतु सदा नगः सर्वयात्राफलावाप्तै यथाशक्ति प्रदक्षिणं सर्वयात्रपलाव्याप्तये यथाशक्तिप्रदक्षिणं करोमि तव सिद्धस्य रुन्दवनागतं जलं शिरसाधारयाम्यध्य सर्वतीर्थपलाप्तये सर्वाभीष्टार्थसिद्ध्यर्थं नमस्कारं करोम्यहं तव सङ्कीर्तनं वेदशास्त्रार्थज्ञानसिद्धये वेदशास्त्रार्थज्ञानसिद्धये संसारेक्षयसागरे गाते सधा दुस्तरे सर्वावद्यजलग्रहैरनुपमे कामादिभङ्गाकुले नानाविभ्रमदुर्भमेमितभया स्तोमादिफेनोत्कटे दुःखोत्कृष्टविषे समुद्धर गुरो मां मग्नरूपं सदा गुरो मां मग्नरूपं सदा मग्नरूपं सदा गुरुस्तोत्रं यः पटेद्भक्तिपूर्वकं तस्य कुष्ठादिरोगाणां निवृत्तिस्त्वरय भमेत् राघवेन्द्रगुरुस्तोत्रं यः पटेद्भक्तिपूर्वकं तस्य कुष्ठाधिरोगणां निवृत्तिस्तरय भवेत् अन्धोपि दिव्यदृष्टिः स्यादेडमो कोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिः स्तोत्रस्यास्य जपाद् भवेत् स्तोत्रस्यास्य जपाद् भवेत् यः स्तोत्रेणै जलमेतेन स्तोत्रेणैवाभिमन्त्रितं तस्य गधा दोषः सर्वे नश्यन्ति तत् क्षणात् यद् वृन्धावनामासाद्यपङ्गुः कञ्जोऽपि वा जनः यद् वृन्धावनामासाद्यपङ्गुः कञ्जोऽपि वा जनः स्तोत्रेण यः कुर्यात् प्रदक्षिणा नमस्कृति स जङ्घालु भवेदेव गुरुराजप्रसादतः सोमासूर्यपरागे च पुष्याख्रादिसमागमे योऽनुत्तमामिधं स्तोत्रमष्टोत्तराशतं जपेत् ूतप्रेतपिशाचादिपीडतस्य न जायते भूतप्रेतपिशाचादिपीडतस्य न जायते एतत् स्तोत्रम् समुच्चार्य गुरुन्धावनान्तिके पुत्रलाभो भवेत् ध्रुवं पुत्रलाभो भवेत् ध्रुवं परवादिजयो भक्त्यादिवर्धनं सर्वाभीष्टार्थसिद्धिः स्यानार्थकार्यविचारणा ्यानार्थकार्यविचारणा राजचोरमहाव्याघ्र सर्पनाख्रादिपीडनं न जयातेस्य स्तोत्रस्य प्रभावात्र संशयः न जायतेस्य स्तोत्रस्य प्रभावा संशयः यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वस्मरन्यः पठेत् स्तोत्रं दिव्यमिदं सदा न हि भवेत् तस्य शुभं किञ्चन किन् त्विष्ठार्थसमृद्धिरेव कमलनाथप्रसादोदयात् कीर्तिदृग् विभूतिरतुला साक्षि हयास्युत्र हि इति श्रीराघवेन्द्राय गुरुराजप्रसादतः कृतं स्तोत्रमिदं दिव्यम् श्रीमहद्धिर्यार्पणाभिधेय पूजाय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्परुक्षाय नमतां कामदेनवे दुर्भादिध्वान्तर वये वैष्णवेन्धिवरेन्दवे श्रीराघवेन्द्रगुरवे नमोऽदया लवे नमोऽत्यन्तदयालवे इति श्रीमद्दप्पण्णाचार्यविरचितम् श्रीराघवेन्द्रस्तोत्रं सम्पूर्णम् ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು